कच्छ से। अभिवादये, अहमस्मि गवीश द्विवेदी। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। आदौ प्रमुखवार्ताः। दिल्ली विधानसभायाः सर्वाभ्यः 70 आसनेभ्यः प्रातः 7:00 सायं 6:00 यावत् भवेत् मतदानम्। स्वतन्त्रं, निष्पक्षं, शान्तिपूर्णं च मतदानार्थं निर्वाचनायोगेन कृताः सर्वसज्जताः। उत्तरप्रदेशस्य मिल्कीपुर अपि उपनिर्वाचनम् अद्य। दिल्ल्याः निर्वाचनसङ्गरे स्पर्धन्ते 69 प्रत्याशिनः। आतिशी, केजरीवाल, सिसोदिया, विजेंद्र गुप्ता, प्रवेश वर्मा, रमेश बिदुडी, संदीप दीक्षित इत्येतादृशानां प्रसिद्धनेतॄणां भाग्यनिर्णयं कुर्युः मतदातारः। अद्य महाकुंभं गच्छेत् प्रधानमन्त्री नरेन्द्र मोदी। संगमे असौ कुर्यात् आस्थामयं पुण्यावगाहनम्। अथ त्रिवेण्यां पूजनानुष्ठानादिकमपि समाचरेत् असौ। एतावता च 38 कोट्यधिकाः श्रद्धालवः महाकुंभे पवित्रस्नानं कृतवन्तः। व्हाइट हाउस इत्यत्र संयुक्तराज्य अमेरिका देशस्य राष्ट्रपतेः ट्रम्प इत्यस्य अथ इस्राएल देशस्य प्रधानमन्त्रिणः नेतन्याहू इत्यस्य च मिथः उपवेशनम्। ट्रम्प इत्यसौ गाजावासिनां स्थायि विस्थापनपरं प्रस्तावं तत्र समुपस्थापितवान्। संयुक्तराज्यामेरिका देशे राष्ट्रीय गुप्त विभागस्य निदेशकपदस्य समीपं प्राप्नोत् भारतमूला तुलसी गबार्ड इत्येषा। सीनेट् समितौ मतदानस्य अनन्तरं गबार्ड इत्येतस्यै भवेत् अन्त्यचक्रीयं मतदानम्। दिल्ली विधानसभा निर्वाचनमालक्ष्य सर्वविधसज्जताः पूर्णाः सन्ति। किञ्च कतिपयनिमेषाणाम् अनन्तरमेव प्रातः 7:00 दिल्ली विधानसभायाः 70 संख्याकेभ्यः आसनेभ्यः मतदानं समारभेत। सायं 6:00 यावत् 1.5 कोट्यधिकाः मतदातारः स्वमताधिकारस्य प्रयोगम् अद्य कुर्युः। दिल्ली निर्वाचनरणे विभिन्नराजनीतिकदलानाम् आहत्य 69 प्रत्याशिनः सन्ति, येषु 3,600 संख्याकाः पुरुषाः, 96 संख्याकाः च महिलाः सन्ति। मतगणना तु फेब्रुवरी मासस्य 8 दिनाङ्के भविष्यति। निष्पक्षमतदानार्थं निर्वाचनायोगः सर्वथा सज्जताम् अकरोत्। विधानसभा निर्वाचनदृशा दिल्ल्यारक्षिविभागेन सुरक्षायाः सुदृढा व्यवस्था कल्पिता अस्ति। सुरक्षार्थं तावत् 200 अर्धसैनिकबलानां दलानि नियोजितानि सन्ति। सहैव प्रभूतसंख्यायां दिल्ल्यारक्षिविभागस्य आरक्षकाः अपि यथास्थलं नियोजिताः सन्ति। मतदातॄन् लोभादिभिः प्रभावितान् कर्तुं राजनीतिकदलानि यथा न प्रभवेयुः तथाविधं निरीक्षणं क्रियमाणमस्ति इति। अयोध्यायाः मिल्कीपुर इत्यत्र उपनिर्वाचनार्थं मतदानमद्य भवेत्। उपनिर्वाचने प्रातः 4.25 संख्याकाः मतदातारः 10 प्रत्याशिनां भाग्यनिर्णयं कुर्युः। निर्वाचनायोगद्वारा स्वतन्त्र, निष्पक्ष, शान्तिपूर्ण निर्वाचनाय व्यापकव्यवस्था कृता अस्ति। प्रमुखप्रत्याशिषु भाजपादलीयः चन्द्रभानुः पासवानः अथ सपादलीयः अजित प्रसादः सम्मिलितौ स्तः। आहत्य 10 प्रत्याशिनः निर्वाचनसङ्गरे अत्र स्पर्धन्ते, येषु महिलाद्वयमपि प्रत्याशिन्यौ स्तः। प्रधानमन्त्री नरेन्द्र मोदी अद्य प्रयागराजे ऐषमः आयोज्यमानस्य महाकुम्भायोजनस्य प्रवासं कुर्यात्। प्रायः प्रातः 11 असौ संगमे पवित्रावगाहनं कुर्यात्। अथ मातृस्वरूपाणां गंगा, यमुना, सरस्वतीनां पूजनार्चनादिकं कुर्यात्। पौषपूर्णिमातः समारब्धम् एतद् भव्यायोजनम् ऐषमः जनवरी मासस्य 13 दिनाङ्कात् प्रवर्तमानमस्ति। एषः हि महोत्सवः विश्वस्मिन् सर्वथा विशालः आध्यात्मिकः, सांस्कृतिकः च समागमः अस्ति, यः श्रद्धालुजनान् आकृष्टान् कुर्वन् अस्ति।
महाकुम्भोत्सवः एषः फेब्रुवरी मासस्य 26 दिनाङ्कं यावत् अर्थात् महाशिवरात्रिं यावत् प्रवर्तित। भारतस्य आध्यात्मिक सांस्कृतिकरिक्थं वर्धयितुं संरक्षितुं च स्वप्रतिबद्धतायाः अनुरूपं प्रधानमन्त्रिणा तीर्थस्थलेषु आधारभूतसंरचनाः सुविधाः च यथाशक्ति वर्धमानाः सन्ति। इतः पूर्वं विगतवर्षस्य डिसेम्बर् मासस्य 13 दिनाङ्के प्रयागराज यात्रावधौ प्रधानमन्त्री सामान्यलोकानां सम्पर्कादिसुविधाभ्यः सेवापरिष्काराय च सार्ध-5,000,000,000 सप्तषष्ट्यधिकैकशतविकासपरियोजनानाम् उद्घाटनं कृतवान् आसीत् इति। बीजापुर दन्तेवाड़ा इत्येतयोः सीमाक्षेत्रे जाते IED इति विस्फोटाक्रमणे सुरक्षाकर्मित्रयं व्रणितं जातम्। विस्फोटाक्रमणे व्रणिताः सुरक्षाकर्मिणः रायपुरस्य चिकित्सालये प्रेषिताः आसन्। व्रणिताः गभीररूपेण आहताः सूच्यन्ते। एतेषां चिकित्सादिकं रायपुरस्थे श्रीनारायणचिकित्सालये प्रवर्तमानमस्ति। बिहारराज्ये केन्द्रप्रशासनेन अथ च राज्यप्रशासनेन युवभ्यः वृत्त्यवसर प्रदातुं सततं प्रयासाः प्रवर्तमानाः सन्ति। एतस्मिन् क्रमे बिहारराज्यस्य मुख्यमन्त्री नीतीशकुमारः एकस्मिन् समारोहे राज्यप्रशासनस्य विभिन्नानां विभागानाम् अन्तर्गतं नवनियुक्तेभ्यः 1,43,63 संख्याकेभ्यः कनिष्ठाभियन्त्रेभ्यः नियुक्तिपत्राणि प्रदत्तवान्। औद्योगिकप्रशिक्षणसंस्थाने अपि मुख्यमन्त्री 96,400 संख्याकेभ्यः अनुदेशकेभ्यः नियुक्तिपत्राणि प्रदत्तवान्। एवं हि आहत्य 37,68 संख्याकेभ्यः अभ्यर्थिभ्यः नियुक्तिपत्राणि प्रदत्तं गतानि। एतस्मिन् प्रसंगे उपमुख्यमन्त्री विजयसिन्हा उक्तवान् यत् नीतीशकुमारेण नूतनोपलब्धयः वाप्ताः सन्ति। परिवर्तमानं बिहारराज्यम् अथ विकसितबिहारराज्यमालक्ष्य नियुक्तिपत्रवितरणकार्यक्रमः एषः तत्र आयोजितं गतः इति। बिहार के लिए आज तकनीकी आयोग के द्वारा जो नियुक्ति दिया गया है एक ऐतिहासिक कदम है। इंफ्रास्ट्रक्चर के क्षेत्र में वर्क डिपार्टमेंट के लिए बहुत जरूरी था, बरसों से लटका हुआ। आज मुख्यमंत्री के नेतृत्व में नियुक्ति पत्र की जो शुरुआत हुई है, हमारा जमीन पर काम करने वाले कनीय अभियंताओं का एक बड़ी संख्या अब उस समस्याओं का समाधान करेगा जिसकी कमी वर्षों से आउटसोर्सिंग के माध्यम से जो उस तरह के वातावरण बन रहे थे, वो समाप्त संविदा कर्मी पर जो रखे जा रहे थे, उस सबसे मुक्ति मिलेगा। उत्तराखंड राज्यस्य अनन्तरम् अधुना गुजरात राज्यम् अपि समाननागरिकसंहिता प्रवर्तनाय सज्जताः समारभत। गुजरात राज्यस्य मुख्यमंत्री भूपेन्द्र पटेलः समाननागरिकसंहितायाः प्रारूपं विधिः च सज्जीकर्तुं शीर्षन्यायालयस्य सेवानिवृत्तायाः न्यायाधीश रञ्जना देसाई इत्येतस्याः अध्यक्षतायां 5 सदस्यात्मिकीं समितिं संघटितवान्। समितिः एषा 45 दिनेषु राज्यप्रशासनस्य समक्षं स्वीयप्रतिवेदनं प्रस्तुतं कुर्यात्, येन च प्रतिवेदनाधारेण प्रशासनं निर्णयं स्वीकुर्यात्। अथ महाकुम्भसम्बद्धाः वार्ताः। भूटान नरेशः जिग्मे खेसर नामग्याल वांगचुक इत्यसौ महाकुम्भक्षेत्रं प्राप्य त्रिवेणीसंगमे पुण्यावगाहनम् अकरोत्। वांगचुक इत्यनेन सह मुख्यमंत्री योगी आदित्यनाथः तदीयमन्त्रिमण्डलस्य सहयोगिनौ स्वतन्त्रदेवसिंहः नन्दगोपालगुप्तानन्दी इत्येतौ अपि संगमे पुण्यावगाहनं कृतवन्तः। सूचना विभागस्य अनुसारेण भूटान नरेशः स्वीय पारंपरिक वेशभूषायां संगमस्नानम् अकरोत्। स्नानात् परं च भूटान नरेशः अक्षयवटस्य हनुमन् मन्दिरस्य च दर्शनं कृतवान्। ऋषिमुनीनां साधुसतां पावनभूमिः प्रयागराजः साम्प्रतमपि साधुभिः सद्भिः वा पूज्यमाना अस्ति। एतस्मिन्नेव सम्पूजनीये प्रयागराजे आयोज्यमाने सनातनसंस्कृतेः महत्त्वपूर्णे महाकुम्भपर्वायोजने सर्वत्रैव संस्कृतमयम् अथ संस्कृतिमयं वातावरणं नयनगोचरी भवति।
प्रयागं गताः श्रद्धालवः साधूनाम् उपदेशैः सन्तृप्ताः मोदमानसाः च दृष्टिं गताः। सनातनसंस्कृतौ कथं विधं महाकुम्भस्य वैशिष्ट्यमस्ति इति संस्कृतभाषया प्राबोधयत् प्रसिद्धः योगगुरुः स्वामी रामदेववर्यः। महाकुंभ अस्माकं सनातनधर्मस्य महापर्व वर्तते। अत्र ज्ञानस्य, भक्तेः, कर्मणश्च त्रयाणाम् अस्माकं साधनानां सङ्गमः वर्तते। सत्यप्रेम करुणायाः सङ्गमः वर्तते। ज्ञानयोग, भक्तियोग, कर्मयोगस्य सङ्गमः वर्तते। ईडा पिङ्गला सुषुम्ना इति त्रयाणां सङ्गमः वर्तते। तथा च ऋग्यजुः त्रयी अस्माकं वर्तते। त्रिवेणी संगम इत्यस्य न केवलं नदीमात्रं प्रतीकम्, अपि तु अस्माकं सर्वा सनातनी या संस्कृति वर्तते तस्यैव सङ्गमः वर्तते। तां संस्कृतिम् अनुसृत्य गङ्गास्नानं, ध्यानं, जप, तप, अनुष्ठानादिकं कृत्वा आत्मनि पवित्रतां वयं धारयामः। कुम्भस्य केवलं लौकिकं महात्म्यम् एव न वर्तते, पारमार्थिक महात्म्यं लौकिकात् अपि अधिकं वर्तते। अत्रावसरे धर्मविषयिणीं व्याख्याम् अपि असौ संस्कृतभाषया एव कृतवान् इति विशेषः। धर्मस्तु पारमार्थिक एव वर्तते। पारमार्थिकस्य तात्पर्यं यदा वयं धर्मं धारयामः जीवने आचरणे, तेन तु अस्माकं जीवने शुचिता आयाति। परं यदा वयं धर्मं धारयामः तदा दैवीशक्तीनां, भगवतः ब्रह्मणश्च आशीर्वादं, परमात्मनः आशीर्वादं वयं प्राप्नुमः। तत् पारमार्थिकं, तत् महात्म्यम् अधिकं वर्तते। एतद्धि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनवाभिः वार्ताभिः सह पुनः उपस्थास्यामः। तावन्मङ्गलं भूयात्।